स्वयंभूर्भावोऽभिमातिशाः विश्वदर्शनिस्वरिस्सावदानस्मत्वजकृतनादिः भागस्वन्नवरेतोऽस्मिदभकृत्वादविशस्य प्रदेतः अयन्ते अस्युपमेख्यर्वान् प्रतीतेन सहुरे विश्वधायः मन्या वज्रन्नभिमामाववृत्स्वहना वदस्योऽन्ददपोत्स्यापि अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरुणम् मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणा सदृशिता मरुत्वः तिग्मेशवायुधारम् दिशानाभिप्रयौ धुनरो अग्निरूपाः अग्निर्वमन्यात्विषितः सहस्वरेणानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् रुनन् प्रमुरनन् शत्रूनो उग्रन्ते पाजो नन्वारुरुद्रे वशीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवीलितो विषं युतजे संधिजाति अकृत्तरुक्त्वया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रम् धारयताम् ध्रुवम् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयम् च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु ध्रुवम् ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयम् च ब्रह्मणस्पतिः अयम् मुहूर्तः सुमुहूर्तोऽस्तु सूर्यकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूलता फलसिद्धिरस्तु ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यौ विन्दे जङ्गामश्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपक्वये सीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां तामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायात्तरायाश्च वाक्या अलक्ष्मीः उपैतुमां देवसखकीर्तिश्च मणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो
अभूतिमसवृद्धिं च सर्वान् निर्नुदवे गृहात् गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरी गुरु सर्वभूतानां त्वये श्रियो मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागो रूपवन्नस्य मयश्रेष्ठजतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रदन्तु निग्धानि निक्लेतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणां यश्चुतिप्रयतो भूत्वा जुहुजादाद्यमन्वहं श्रियः पञ्चदशश्रञ्ज श्रीकामः सततं आनन्दकर्दमश्चैव चिक्लेदयिति विश्रुताः रषयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनधारी महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये అయిపోయిందండి హారం ఇచ్చారు పుష్పాలు ఇచ్చారు కూర ఓం హ్రీశ్చ తే లక్ష్మీశ్చ పత్న్యో అహోరాత్రే